ॐ अथ पुरुषसूक्तम्। ॐ तच्छयोरावृणीमहे। ॐ तच्छंयोरावृणीमहे। ॐ तच्छंयोरावृणीमहे। गातुं यज्ञाय गातुं यज्ञाय गातुं यज्ञाय गातुं यज्ञपतये गातुं यज्ञपतये गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः। दैवी स्वस्तिरस्तु नः। दैवी स्वस्तिरस्तु नः। ॐ तच्छयोरावृणीमहे। गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः। ॐ तच्छंयोरावृणीमहे। गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः। ॐ तच्छंयोरावृणीमहे। गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः। स्वस्तिर्मानुषेभ्यः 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 ऊर्ध्वञ्जिगातु भेषजम् ऊर्ध्वञ्जिगातु भेषजम् ऊर्ध्वञ्जिगातु भेषजम् तन्नो अस्तु द्विपदे शन्नो अस्तु द्विपदे शन्नो अस्तु द्विपदे षञ्चतुष्पदे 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 स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे षञ्चतुष्पदे स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ तच्छयोरावृणीमहे। गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः। स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे षञ्चतुष्पदे ॐ तच्छंयोरावृणीमहे। गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः। स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ तच्छंयोरावृणीमहे। गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः। स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षा पुरुषः ॐ सहस्रशीर्षः पुरुषः
Om Sahasrashirsha Purushaha Just a little bit longer. Sahasrashirsha Purushaha. Sahasrashirsha Purushaha Sahasraksha Sahasrapat. Sahasrakshas Sahasrapat Sahasrakshas Sahasrapat Om Sahasrashirsha Purushaha. Sahasraksha Sahasrapat. Om Sahasrashirsha Purushaha Sahasrakshas Sahasrapat Om Sahasrashirsha Purushaha Sahasrakshas Sahasrapat Sabhumim Vishvato Vrutva. Sabhumyam Vishvato Vrutva Sabhumyam Vishvato Vrutva Atyatishtat Dashangulam. Atyatishtatashangulam Atyatishtatashangulam Sabhumim Vishvato Vrutva. Atyatishtat Dashangulam. Sabhumyam Vishvato Vrutva Atyatishtatashangulam Sabhumyam Vishvato Vrutva Atyatishtatashangulam Om Sahasrashirsha Purushaha. Sahasraksha Sahasrapad. Sabhumim Vishvato Vrutva. Atyatishtat Dashangulam. Om Sahasrashirsha Purushaha Sahasrakshas Sahasrapat Sabhomyam Vishvato Vrutva Atyatishtatashangulam Om Sahasrashirsha Purushaha Sahasrakshas Sahasrapat Sabhomyam Vishvato Vrutva Atyatishtatashangulam Purusha evedagam sarvam. Purusha evedagam sarvam Purusha evedagam sarvam Yat bhutan yat cha bhavyam. Yat bhutan yat cha bhavyam Yat bhutan yat cha bhavyam Purusha evedagam sarvam. Yat bhutan yat cha bhavyam. Purusha evedagam sarvam Yat bhutan yat cha bhavyam Purusha evedagam sarvam Yat bhutan yat cha bhavyam Utamrtatvasyeshanaha. Utamrtatvasyeşanaha Utamrtatvasyeşanaha Yadanne natirohati. Yadannena tirohati Yadannena tirohati Utamrtatvasyeshanaha. Yadanne natirohati. Utamrtatvasyeşanaha Yadannena tirohati Utamrtatvasyeşanaha Yadannena tirohati Purusha evedagam sarvam. Yat bhutan yat cha bhavyam. Utamrtatvasyeshanaha. Yadanne natirohati. Purusha evedagam sarvam Yat bhutan yat cha bhavyam Utamrtatvasyeşanaha Yadannena tirohati Purusha evedagam sarvam Yat bhutan yat cha bhavyam Utamrtatvasyeşanaha Yadannena tirohati
ॐ एतावानस्य महिमा ॐ एतावानस्य महिमा एतावानस्य महिमा अथो ज्यायागश्च पूरुषः अतोऽध्यायागश्च पूरुषः अतोऽध्यायागश्च पूरुषः एतावानस्य महिमा अतो ज्यायागश्च पूरुषः एतावानस्य महिमा अथोऽध्यायागश्च पूरुषः एतावानस्य महिमा अथोऽध्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि पादोऽस्य विश्वभूतानि पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादस्यामृतं दिवि त्रिपादस्यामृतं दिवि पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि ॐ एतावानस्य महिमा अतो ज्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि ॐ एतावानस्य महिमा अथोऽध्यायागश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि ॐ एतावानस्य महिमा अथोऽध्यायागश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदायत् पुरुषः त्रिपादोर्ध्व उदयत्पुरुषः त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः पादोऽस्येह भवात् पुनः पादोऽस्येह भवात् पुनः त्रिपादूर्ध्व उदायत् पुरुषः पादोऽस्येह भवात् पुनः त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् ततो विश्वं व्यक्रामत् ततो विश्वं व्यक्रामत् शासनानशने अभि शासनानशने अभि शासनानशने अभि ततो विश्वं व्यक्रामत् शासनानशने अभि ततो विश्वं व्यक्रामत् शासनानशने अभि ततो विश्वं व्यक्रामत् शासनानशने अभि त्रिपादोर्ध्व उदयत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि
तस्माद् विराडजायत तस्मात् विराडजायत तस्मात् विराडजायत विराजो अधिपूरुषः विराजो अधिपूरुषः विराजो अधिपूरुषः तस्माद् विराडजायत विराजो अधिपूरुषः तस्मात् विराडजायत विराजो अधिपूरुषः तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत स जातो अत्यरिच्यत स जातो अत्यरिच्यत पश्चाद् भूमिमथो पुरः पश्चात् भूमिमठो पुरः पश्चात् भूमिमठो पुरः स जातो अत्यरिच्यत पश्चाद् भूमिमथो पुरः स जातो अत्यरिच्यत पश्चात् भूमिमठो पुरः स जातो अत्यरिच्यत पश्चात् भूमिमठो पुरः तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद् भूमिमथो पुरः तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमठो पुरः तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमठो पुरः यत्पुरुषेण हविषा यत्पुरुषेण हविषा यत्पुरुषेण हविषा देवा यज्ञमतन्वत देवा यज्ञमतन्वत देवा यज्ञमतन्वत यत्पुरुषेण हविषा देवा यज्ञमतन्वत यत्पुरुषेण हविषा देवा यज्ञमतन्वत यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् वसन्तो अस्यासीदाज्यम् वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्धविः ग्रीष्म इत्थमः शरद्धविः ग्रीष्म इत्थमः शरद्धविः वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्धविः वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्थमः शरद्धविः वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्थमः शरद्धविः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्धविः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्थमः शरद्धविः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्थमः शरद्धविः
सप्तास्यासन् परिधयः सप्तास्यासन् परिठयः सप्तास्यासन् परिठयः त्रिसप्तसमिधः कृताः त्रिसप्तसमिधः कृताः त्रिसप्तसमिधः कृताः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः सप्तास्यासन् परिठयः त्रिसप्तसमिधः कृताः सप्तास्यासन् परिठयः त्रिसप्तसमिधः कृताः देवायज्ञम् तन्वानाः देवायत्यज्ञन्तन्वानाः देवायत्यज्ञन्तन्वानाः अबध्नन् अबध्नन् पुरुषं पशुम् अबध्नन् पुरुषं पशुम् अबध्नन् पुरुषं पशुम् देवायज्ञम् तन्वानाः अबध्नन् पुरुषं पशुम् देवायत्यज्ञन्तन्वानाः अबध्नन् पुरुषं पशुम् देवायत्यज्ञन्तन्वानाः अबध्नन् पुरुषं पशुम् सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवायज्ञम् तन्वानाः अबध्नन् पुरुषं पशुम् सप्तास्यासन् परिठयः त्रिसप्तसमिधः कृताः देवायत्यज्ञन्तन्वानाः अबध्नन् पुरुषं पशुम् सप्तास्यासन् परिठयः त्रिसप्तसमिधः कृताः देवायत्यज्ञन्तन्वानाः अबध्नन् पुरुषं पशुम् तयज्ञम् बर्हिषि प्राक्षन् तं यज्ञं बर्हिषि प्रौक्षन् तं यज्ञं बर्हिषि प्रौक्षन् पुरुषं जातमग्रतः पुरुषं जातमः क्रतः पुरुषं जातमक्रतः तयज्ञम् बर्हिषि प्राक्षन् पुरुषं जातमग्रतः तं यज्ञं बर्हिषि प्रौक्षन् पुरुषं जातमक्रतः तं यज्ञं बर्हिषि प्रौक्षन् पुरुषं जातमक्रतः तेन देवा अयजन्ता तेन देवा अयजन्त तेन देवा अयजन्त साध्या ऋषयश्च ये साठ्या ऋषयश्च ये साठ्या ऋषयश्च ये तेन देवा अयजन्ता साध्या ऋषयश्च ये तेन देवा अयजन्त साठ्या ऋषयश्च ये तेन देवा अयजन्त साठ्या ऋषयश्च ये तञ्यज्ञम् बर्हिषि प्राक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्ता साध्या ऋषयश्च ये तं यज्ञं बर्हिषि प्रौक्षन् पुरुषं जातमक्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तं यज्ञं बर्हिषि प्रौक्षन् पुरुषं जातमक्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः तस्मात् यज्ञात् सर्वहुतः
तस्मात् यज्ञात् सर्वहुतः सम्भृतं पृषदाज्यम् सम्भृतं पृषदात्यं सम्भृतं पृषदात्यम् तस्माद्यज्ञात् सर्वहुतः सम्भृतं पृषदाज्यम् तस्मात् यज्ञात् सर्वहुतः सम्भृतं पृषदात्यम् तस्मात् यज्ञात् सर्वहुतः सम्भृतं पृषदात्यम् पशुगस्तागश्चक्रे वायव्यान् पशुगस्तागश्चक्रे वायव्यान् पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये आरण्यान् ग्राम्याश्च ये आरण्यान् ग्राम्याश्च ये पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं पृषदाज्यम् पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः सम्भृतं पृषदाज्यम् पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः सम्भृतं पृषदाज्यम् पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः तस्मात् यज्ञात् सर्वहुतः तस्मात् यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे ऋचः सामानि जज्ञिरे ऋचः सामानि जज्ञिरे तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे तस्मात् यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे तस्मात् यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् छन्दागंसि जज्ञिरे तस्मात् छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत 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 छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मात् यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मात् यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे
छन्दागंसि जग्निरेतस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त तस्मादश्व अजायन्त तस्मादश्व अजायन्त ये केचो भयादतः ये केचोभयादतः ये केचोभयादतः तस्मादश्वा अजायन्त ये केचो भयादतः तस्मादश्व अजायन्त ये केचोभयादतः तस्मादश्व अजायन्त ये केचोभयादतः गावो हजज्ञिरे तस्मात् गावो हजग्निरेतस्मात् गावो हजग्निरेतस्मात् तस्मात् जाता अजावयः तस्माज्जात अजावयः तस्माज्जात अजावयः गावो हजज्ञिरे तस्मात् तस्मात् जाता अजावयः गावो हजग्निरेतस्मात् तस्माज्जात अजावयः गावो गावो हजग्निरेतस्मात् तस्माज्जात अजावयः तस्मादश्वा अजायन्त ये केचो भयादतः गावो हजज्ञिरे तस्मात् तस्मात् जाता अजावयः तस्मादश्व अजायन्त ये केचोभयादतः गावो हजग्निरेतस्मात् तस्माज्जात अजावयः तस्मादश्व अजायन्त ये केचोभयादतः गावो हजग्निरेतस्मात् तस्माज्जात अजावयः यत्पुरुषं व्यदधुः यत्पुरुषं व्यदधुः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् कटिधा व्यकल्पयन् कटिधा व्यकल्पयन् यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् यत्पुरुषं व्यदधुः कटिधा व्यकल्पयन् यत्पुरुषं व्यदधुः कटिधा व्यकल्पयन् मुखं किमस्य कौ बाहु मुखं किमस्य कौ बाहू मुखं किमस्य कौ बाहू कावूरुपादावुच्येते कावूरूपादा उच्येते कावूरूपादावुच्येते मुखं किमस्य कौ बाहु कावूरुपादावुच्येते मुखं किमस्य कौ बाहू कावूरूपादावुच्येते मुखं किमस्य कौ बाहू कावूरूपादावुच्येते यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरुपादावुच्येते यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहू कावूरूपादावुच्येते यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहू कावूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् ब्राह्मणोऽस्य मुखमासीत्
ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः बाहुराजन्यः कृतः बाहुराजन्यः कृतः ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः ऊरू तदस्य यद्वैश्यः ऊरू तदस्य यद्वैश्यः तत्यागं शूद्रो अजायत फत् फत्भ्यागं शूद्रो अजायत फत्भ्यागं शूद्रो अजायत ऊरू तदस्य यद्वैश्यः तत्यागं शूद्रो अजायत ऊरू तदस्य यद्वैश्यः फत्भ्यागं शूद्रो अजायत ऊरू तदस्य यद्वैश्यः फत्भ्यागं शूद्रो अजायत ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः तत्यागं शूद्रो अजायत ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः फट्भ्यागं शूद्रो अजायत ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः फट्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चन्द्रमा मनसो जातः चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत चक्षो सूर्यो अजायत चक्षो सूर्यो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च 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 प्राणाद् वायुरजायत प्राणाद् वायुरजायत प्राणाद् वायुरजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत नाभ्या आसीदन्तरिक्षम्
नाभ्या आसीदन्तरिक्षम् नाभ्या आसीदन्तरिक्षम् शीर्ष्णो द्यौः समवर्तत शीर्ष्णोत्यौ समवर्तत शीर्ष्णोत्यौ समवर्तत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौः समवर्तत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोत्यौ समवर्तत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोत्यौ समवर्तत पद्भ्याम् भूमिर्दिशश्रोत्रात् पद्भ्यां भूमिर्दिशश्रोत्रात् पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् तथा लोकागम् अकल्पयन् तथा लोकागम् अकल्पयन् पद्भ्याम् भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौः समवर्तत पद्भ्याम् भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् नाभ्या आसीदन्तरिक्षम् शीर्ष्णोत्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् नाभ्या आसीदन्तरिक्षम् शीर्ष्णोत्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् वेदाहमेतं पुरुषं महान्तम् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णम् तमसस्तु पारे आदित्यवर्णन्तमसस्तु पारे आदित्यवर्णन्तमसस्तु पारे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णन्तमसस्तु पारे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णन्तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः सर्वाणि रूपाणि विचित्य धीरः सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनं यदास्ते नामानि कृत्वाभिवदन यदास्ते नामानि कृत्वाभिवदन यदास्ते सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनं यदास्ते सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन यदास्ते सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन यदास्ते वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः
नामानि कृत्वाभिवदनं यदास्ते वेदामेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन यदास्ते वेदाहमेतं पुरुषं महान्तम् आदित्यवन्नन्तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन यदास्ते Pranimya, we can't hear you. धाता पुरस्ताप्यमुदा जकार Thata purastatyamuda jahara Thata purastatyamuda jahara शक्रः प्रविद्वान् प्रदिशश्च तस्रः शक्रः प्रविद्वान् प्रदिशश्च तस्रः शक्रः प्रविद्वान् प्रदिशश्च तस्रः धाता पुरस्ताप्यमुदा जकार शक्रः प्रविद्वान् प्रदिशश्च तस्रः धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति तमेवं विद्वानमृत इह भवति तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते नान्यः पन्था अयनाय विद्यते नान्यः पन्था अयनाय विद्यते तमेवं विद्वानमृत तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः यज्ञेन यज्ञमयजन्त देवाः यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तानि धर्माणि प्रथमान्यासन् तानि धर्माणि प्रथमान्यासन् यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते ते हनाकं महिमानः सचन्ते ते हनाकं महिमानः सचन्ते
यत्र पूर्वे साध्याः सन्ति देवाः यत्र पूर्वे साध्याः सन्ति देवाः यत्र पूर्वे साध्याः सन्ति देवाः ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः Now you just repeat once after me. Om Tatchayoravrumimahe Gato Yajnaya Gato Yajnapataye Daivi Swastirastu Naha Swastirmanushe Urdhanjigatu Bheshajam Shanno Astu Dvipade Shanchatushpade Om Shanti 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 ॐ तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः Om Sahasrashirusha Purushaha Sahasraksha Sahasrapad Sabhumim Vishvato Vrutva Atyatishtat Dashangulam ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठत्तशाङ्गुलम् Purusha evedagum sarvam Yat bhutan yat cha bhavyam Utamrtatvasyeşanaha Yadannena tirohati पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति Etavanasya mahima Ato jyayagashcha purushaha Pado osya vishva bhutani Tripadasya divi एतावानस्य महिमा अतोऽध्यायागश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि Tripadurtva udait purushaha Pado osyeha bhavat punaha Tato vishvam vyakramat Sashana nashani abhi त्रिपादोऽध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः
ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्विरादजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमठो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्मः शरद्धविः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीराज्यं ग्रीष्म इत्थमः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञम् तन्वानाः अबध्नन् पुरुषं पशुम् सप्तस्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अबध्नन् पुरुषं पशुम् तैयज्ञम् बर्हिषि प्राक्ष्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमः क्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् पृषदाज्यम् पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं पृषदाज्यं पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचो भयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः तस्मादश्वा अजायन्त ये केचोभयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं हिमस्य कौ बाहु कावूरुपादावुच्येते यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहुः कावूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यत्वैश्यः पथ्यागं शूत्रो अजायत ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो
अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत पद्भ्याम् भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् नाभ्या आ- नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् वे- वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णन्तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ शान्ति शान्ति शान्तिः